वन्दे सिन्दूरवर्णाभं लोहितम्बरभूषितम् रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम्। सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितं वचस्त्वमाशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपुषं तदा स रामदूत आशयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरी निजासयुग्ममास्थितौ कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपीशनाथ सेवकं समस्तनीतिमार्गगं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषित कपीन्द्र सख्यमाकरोत् स्वकार्यसाधक प्रभुः प्रचण्ड वेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृद्दृशास्य वासनाशकृत् विभीषणेन सख्यकृत् विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातु धतकम्। नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलं कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम्। नभस्वदात्मजेन भास्वतात्वया कृता महासहायता यया द्वयोर्हितं यभूत् स्वकृत्यतः सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम्। इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः प्लवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणीवत्सरेणङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम्। वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितम् रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम्। सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितं वचस्त्वमाशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपुषं तदा स
स रामदूत आशयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरी निजासयुग्ममास्थितौ कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपीशनाथ सेवकं समस्तनीतिमार्गगं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषित कपीन्द्र सख्यमाकरोत् स्वकार्यसाधक प्रभुः प्रचण्ड वेगधारिणं नगेन्द्र गर्वहारिणं फणीशमातृगर्वहृद्दृशास्य वासनाशकृत् विभीषणेन सख्यकृत् विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधतकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलं कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम् नभस्वदात्मजेन भास्वतात्वया कृता महासहायतायया द्वयोर्हितं यभूत् स्वकृत्यतः सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः प्लवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विहौ नेत्राङ्गनन्दधरणी वत्सरेणङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितम् रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितं वचस्त्वमाशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपशं तदा स रामदूत आशयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरी निजासयुग्ममास्थितौ कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपीशनाथ सेवकं समस्तनीतिमार्गगं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषित कपीन्द्र सख्यमाकरोत् स्वकार्यसाधक प्रभुः प्रचण्ड वेगधारिणं नगेन्द्र गर्वहारिणं फणीशमातृगर्वहृद्दृशास्य वासनाशकृत् विभीषणेन सख्यकृत् विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधतकम्
नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलं कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम् नभस्वदात्मजेन भास्वतात्वया कृता महासहायतायया द्वयोर्हितं यभूत् स्वकृत्यतः सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः लवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणीवत्सरेणङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितम् रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितं वचस्त्वमाशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपुषं तदा स रामदूत आशयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरी निजासयुग्ममास्थितौ कृतो हि कोसलाधिपौ कपीशराजसन्निधौ विदहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपीशनाथ सेवकं समस्तनीतिमार्गगं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषित कपीन्द्रसख्यमाकरोत् स्वकार्यसाधक प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृद्दृशास्य वासनाशकृत् विभीषणेन सख्यकृत् विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातु धतकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलं कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम् नभस्वदात्मजेन भास्वतात्वया कृता महासहायतायया द्वयोर्हितं यभूत् स्वकृत्यतः सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम्
इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः प्लवङ्गराज सत्कृपा कटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणीवत्सरेणङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितम् रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितं वचस्त्वमाशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपशं तदा स रामदूत आशयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरी निजासयुग्ममास्थितौ कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपीशनाथ सेवकं समस्तनीतिमार्गगं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषित कपीन्द्रसख्यमाकरोत् स्वकार्यसाधक प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृद्दृशास्य वासनाशकृत् विभीषणेन सख्यकृत् विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातु धतकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलं कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम् नभस्वदात्मजेन भास्वता त्वया कृता महासहायताय याद्वयोर्हितं यभूत् स्वकृत्यतः सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्यवालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः प्लवङ्गराज सत्कृपा कटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणीवत्सरेणङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितम् रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं
सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितं वचस्त्वमाशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपशं तदा स रामदूत आशयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरी निजासयुग्ममास्थितौ कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपीशनाथ सेवकं समस्तनीतिमार्गगं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषित कपीन्द्र सख्यमाकरोत् स्वकार्यसाधक प्रभुः प्रचण्ड वेगधारिणं नगेन्द्र गर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनाशकृत् विभीषणेन सख्यकृत् विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातु धतकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलं कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम् नभस्वदात्मजेन भास्वतात्वया कृता महासहायतायया द्वयोर्हितं यभूत् स्वकृत्यतः सुकण्ठ आपतारकां रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः प्लवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विहौ नेत्राङ्गनन्दधरणीवत्सरेणङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितम् रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकं सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हि यो हितं वचस्त्वमाशु धैर्यमाश्रयात्र वो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्य वानराधिनाथ आपशं तदा स रामदूत आशयः सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरी निजासयुग्ममास्थितौ कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपीशनाथ सेवकं समस्तनीतिमार्गगं प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषित कपीन्द्र सख्यमाकरोत् स्वकार्यसाधक प्रभुः प्रचण्ड वेगधारिणं नगेन्द्र
नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिका प्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम् नभस्वदात्मजेन भास्वतात्वया कृता महासहायतायया द्वयोर्हितं यभूत् स्वकृत्यतः सुकन्ध आपतारकां रघुत्तमो विदेहजां निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजेह्नियः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः प्लवङ्गराज सत्कृपा कटाक्ष भाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणी वत्सरेणङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् ओमिति श्रीहनुमत्ताण्डवस्तोत्रम्। हर रोज नई वंदना के लिए प्रातः स्तुति को अभी सब्सक्राइब करें। प्रभु आप पर कृपा करें।